ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। सरस्वती वंदना। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमा माद्यां जगद्व्यापिनीं वीणापुस्तकधारिणीमभयदां जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां बुद्धिप्रदां शारदा। ध्येय मंत्रः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्। संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। ओम नमः सर्वेभ्यः। स्वागतम् अस्यां श्रीमद्भगवद्गीता शिक्षण कक्षायाम्। आचार्यचरणेषु प्रणामाः। इदानीम् अहं निवेदयामि आचार्य हरिदेव शास्त्री महाभागान् यत् कृपया अद्यतनी एषा कक्षा प्रारम्भः भवतु इति। आचार्य हरिदेव शास्त्री महाभागः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। वंशीविभूषितकरानवनीरदावत् पीताम्बराधरणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं जाने। गीता सुगीता कर्तव्या किमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद् विनिसृता। ओम श्री परमात्मने नमः। हरि ओम जी। हरि ओम। मम ध्वनि आयाति जी? आं महोदय स्पष्टम्। स्पष्टम् अस्तु। अद्य सितंबर मासस्य पंचमः दिनाङ्कः। अद्य शिक्षक दिवसः। अस्माकं भूतपूर्व राष्ट्रपति डॉक्टर राधा सर्वपल्ली राधाकृष्णन् महोदयस्य अत्र जन्म जयन्ती, तस्मात् पूरे समग्रेपि देशे संस्कृत दिवसत्वेन तत्र आयोजिता भवति। वस्तुतः भारतीय परंपरानुसारं तु गुरुपूजायाः दिवसः तु अस्माकम् आषाढपूर्णिमा इति भवति, परन्तु एषः दिवसः संस्कृत शिक्षकत्वेन तत्र अङ्गीकृतः अस्ति। अतः वयं सर्वे
शिक्षकस्य का भूमिका राष्ट्रे देशे परिवारे समाजे सर्वत्र कुत्रचित् एवं तु यदि वयं पश्यामः तर्हि परिवारे आरम्भे तु माता एव सर्वप्रथमा शिक्षिका भवति, अनन्तरं सर्वेषां माता प्रथमो गुरु, गृहं प्रथमा पाठशाला। एवं तथापि अद्यतन 5 दिनाङ्कः एषः शिक्षक दिवसः अस्माकं सर्वेषां कृते अभिनन्दनीयः अस्माभिः। वयं सर्वेपि अधिकांशाः शिक्षाक्षेत्रे जगति रममाणाः शिक्षाया कार्यमेव कुर्वन्तः स्मः। अध्ययनम् अध्यापनं सर्वम् एतत् शिक्षा सम्बन्धमेव अस्ति। अतः शिक्षक दिवसस्य पुनश्च हार्दिका शुभकामना अभिनन्दनं च। अस्तु, विषयं प्रविशामः। वयं तृतीयाध्यायस्य श्लोकानां व्याख्यां कुर्वन्तः स्मः। 33 श्लोकपर्यन्तं वयं व्याख्यां कृतवन्तः। तत्र तृतीयाध्यायस्य आरम्भे एव कृष्णेन भगवता कृष्णस्य चरणयो नमस्कुर्वन् अर्जुनः प्रार्थनां कृतवान् आसीत् यत् यद्ध्यायसि चेत् कर्मणास्ते मता बुद्धि जनार्दन तत् किं कर्मणि घोरे मां नियोजयसि केशव या मिश्रेणैव वाक्येन बुद्धि मोह्यसीव मे तदेकं पद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। अत्र अर्जुनस्य शङ्कायाः समाधानार्थं कर्मयोग नामकस्य तस्य तृतीयाध्यायस्य तत्र तृतीयाध्यायस्य नाम अस्ति। तत्र भगवान् कृष्णः अर्जुनस्य सर्वविध शङ्का समाधानं कुर्वन् अस्ति। अतः अस्माकमपि यदि शङ्का भवति एतैः सूत्रे वयमपि स्वस्य शङ्कायाः समाधानं कर्तुं शक्नुमः। 22तमः श्लोकः तथा 23तमः श्लोकः, श्लोकद्वयमेव तत्र भगवता कृष्णेन स्वस्य उदाहरणं दत्वा स्पष्टीकृतं यत् यद्यपि मम कृते अत्र किमपि कर्तव्यं नास्ति तथापि अहं यदि हि अहं न वर्तेयं कर्मणि उत्तन्द्रितः मम वर्तमान वर्तन्ते मनुष्याः पार्थ सर्वशः। अतः हे पार्थ, यदि अहं कर्म न करोमि, यद्यपि मम कृते किमपि कर्म नास्ति एव, मया किमपि प्राप्तव्यमपि नास्ति, तथापि अहं कर्तव्यकर्मणां मया यत् करणीयमस्ति तत् करोमि। सर्वेपि जनाः यतो हि सर्वैः अपि यद्यदाचरति श्रेष्ठः तद्ददेवेतरो जनाः। अतः मया सर्वेपि जनाः मम मार्गमेव अनुसरेयुः इति मत्वा एतां महती हानि न भवेत् इति मत्वा एव अहमपि स्वकर्मणे लग्नः भवामि इति। पुनश्च भगवान् कृष्ण अग्रिमे श्लोके 24तमः श्लोकः तत्र वदति उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः। उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामि माः प्रजाः। एवं अत्र पदच्छेदा उत्सीदेयुः इमे, अत्र उत्सीदेयुः इमे, अत्र विसर्ग संधि अस्ति। इमे लोकाः, अत्र विसर्गस्य लोपः अस्ति। न कुर्यां मकारस्य अनुसारः अस्ति। कर्म चेत् अहम् उत्सीदेयुः इमे लोकाः न कुर्यां कर्म चेत् अहम् शङ्करस्य च कर्ता स्याम्। अत्र संयोगः अस्ति। स्याम् उपहन्याम् इमाः प्रजाः। एवं पदच्छेदः अस्ति। अत्र व्याकरणदृष्ट्या उत्सीदेयुरिमे अत्र विसर्ग संधि मया सूचितमेव। लोकाः नात्र विसर्गस्य लोपः अस्ति चेदहम् अत्रापि तकारस्य दकारः अस्ति, अतः जषत्व संधि अस्ति। शङ्करस्य एतत् संक्रि अच् एवं शङ्कर भावे अस्य एतस्य व्युत्पत्तिः भवति। शङ्कर सम उपसर्ग क्री धातु अस्ति, पुनः अत् प्रत्यन्तेन शङ्कर इति पदस्य कृदन्तपदमस्ति। कर्ता क्री धातु तित्रिच् प्रत्ययः अस्ति। अत्र कर्ता एवं रूपं निष्पन्नं भवति। अन्वयः अहं, भगवान् कृष्ण स्वस्य कृते वदति अहं
कर्म न कुर्याम चेत इमे लोकाः उत्सीदेयुः शंकरस्य च कर्तास्याम् इमाः प्रजाः उपहन्याम्। अन्वय पुनः एक बार ध्यानेन श्रवणीयम्। अन्वयः श्रवणीयः। अहं कर्म न कुर्याम चेत् इमे लोकाः उत्सीदेयुः शंकरस्य च कर्तास्याम् इमाः प्रजाः उपहन्याम्। एवं अन्वय क्रमः अस्ति। अहं भगवान कृष्ण स्वस्य कृते वदति अहम् इत्युक्ते अहं भगवान कृष्णः कर्म न कुर्याम, यदि कर्तव्यस्य पालनं न कुर्याम, न विधेयं नाचरेयं चेत् न कुर्याम नाचरेयम् इमे लोकाः एतानि भुवनानि एषः संसारः इमे लोका उत्सीदेयुः इनानि भुवनानि अथवा उत्सीदेयुः उत्सीदेत् उत्सीदेत् उत्सीदेताम् उत्सीदेयुः उपसर्ग सिद्ध धातु अस्ति अत्र विधिलिङ्ग लकार उत्तम पुरुष बहुवचनस्य रूपम् अस्ति। उत्सीदेयुः इत्युक्ते विनश्येयुः विनष्टः भवेयुः इमे लोकाः एतानि भुवनानि विनष्टानि स्युः विनष्टानि भवेयुः। पुनश्च शंकरस्य च कर्तास्याम् शंकरस्य कर्ता वयं द्वितीय प्रथमाध्याय नश्यन्ति कुलस्त्रया शंकरस्य च तत्र वर्णशंकरस्य स्यात्। शंकरस्य इत्युक्ते तत्र विरुद्ध भावद्वयस्य समन्वयः यदा करणीयः भवति तत्र शंकर स्थितिः भवति। एवं भगवान् कृष्ण अत्रापि एकत्र तु वदति कर्म कर्तव्यमस्ति, पुनः अत्र यदि भगवान् अहं स्वयं कर्म न करिष्यामि तर्हि शंकरस्य कर्ता स्याम्। तत्र शंकर क्रियायाः शंकरस्य संक्रमणस्य सांकर्यस्य कर्ता स्याम् कर्ता भवेयमहम्। अतः इमाः प्रजा उपहन्याम्। पुनः एताः प्रजाः एतान् जनान् इमाः प्रजा इत्युक्ते एतान् जनान् उपहन्याम् विनाशेयम्। अतः तदर्थमेव मया कर्म किमपि प्राप्ति न करणीया अस्ति, किमपि मम कर्तव्यं नास्ति, तथापि मम एषा दृष्टिः अस्ति अभिप्रायः अस्ति अत्र कि यदि अहं कर्म न आचरेम् अहं कर्तव्यस्य पालनं न कुर्याम् तर्हि भुवनानि नष्टानि भविष्यन्ति इमे लोका इमयं संसारे विकृतिः आगमिष्यति। किञ्च अहमेव शंकरस्य कारणं स्याम् प्रजानाशकं च भवेयम्। तदर्थं मया कर्मणः पालनम् एतत् करणीयमेव इति अभिप्रायः अस्ति। अर्थात यदि मैं कर्म न करूं, यदि हम कर्म न कुर्याम तो ये सब इमे लोकाः, ये सब कौन है, इस संसार में रहने वाले सर्वे लोकाः प्राणिनाः मनुष्याः सर्वे उत्सीदेयुः नष्टभ्रष्टाः भविष्यन्ति हो जाएंगे और वर्ण संकर कारक स्थिति अपनी भविष्यति। इसलिए इस समस्त प्रजा को नष्ट करने वाला भी मैं बनूं, इसलिए मैं सब ये नहीं करना चाहता। अतः भवता अपि अर्जुन स्वस्य कर्तव्यस्य पालनं करणीयमेव इति अभिप्रायः अस्ति। स्पष्टं जी? हरि ओम जी। हरि ओम। महोदय स्पष्टम्। अस्तु। अग्रिमः श्लोकः 25तमः श्लोकः। सक्ता कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तः चिकीर्षुर्लोकसंग्रहम्। सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तः
चिकीर्षुर्लोकसंग्रहम्। पदच्छेदास्ति सक्ता कर्मणि अविद्वांसः। कर्मण्यविद्वांसत्र संधि विच्छेदास्ति यण संधि कर्मणि अविद्वांसः विसर्गस्य अस्ति। यथा कुर्वन्ति भारत कुर्यात् तकारस्य दकारास्ति विद्वान् तथा असक्तः चिकीर्षुः विसर्गस्य अत्र विसर्गस्य रेकारः अस्ति रेफा अस्ति चिकीर्षुः लोकसंग्रहम् एवं पदच्छेदास्ति सक्ता कर्मणि अविद्वांसो यथा कुर्वन्ति भारत कुर्यात् विद्वान् तथा असक्तः चिकीर्षुः लोकसंग्रहम् एवं पदच्छेदः अस्ति अत्र। इदानीम् अन्वयः भारत अविद्वांसः कर्मणि सक्ताः। अविद्वांसः कर्मणि सक्ताः यथा कुर्वन्ति तथा अविद्वांसः कर्मणि सक्ताः यथा कुर्वन्ति तथा विद्वान् असक्तः लोकसंग्रहं चिकीर्षुः कुर्यात्। अन्वय पुनः द्रष्टव्य। भारत अविद्वांसः कर्मणि सक्ता यथा कुर्वन्ति तथा विद्वान् असक्तः लोकसंग्रहं चिकीर्षुः कर्म कुर्यात् इति अन्वयः। संधि विच्छेदः पूर्वमेव यद्यपि मया सूचितं तथापि कर्मण्य विद्वांसः यण संधि अस्ति अत्र विद्वांसो तथा अत्र विसर्गस्य ओ अस्ति कुर्यात् विद्वान् तकारस्य दकारः अस्ति तथा असक्तः दीर्घ संधि अस्ति अत्र असक्तश्चिकीर्षुः अत्र विसर्गस्य असक्तः चिकीर्षुः विसर्गस्य विसर्ग संधि अत्रापि अस्ति। चिकीर्षुर लोकसंग्रहम् अत्रापि विसर्ग संधि अस्ति विसर्गस्य रेफा अस्ति। एवं संधि विच्छेदः कृदन्त रूपम् अस्ति अत्र विद्वान् विद धातु शत्रु प्रत्ययतेन वसु आदेशः भवति तत्र तेन विद्वान् इति विद्वस् तथा विद्वस् भवति पुनः प्रथमा विभक्ति एकवचने तत्र विद्वान् इति रूपं सिद्धं भवति विद्वस् विद वसु विद्वस् शत्रे आदेशेन तत्र विद्वान् इति रूपं भवति तथा तस्य प्रथमा विभक्ति एकवचने रूपं विद्वान् इति भवति। सक्ताः सक धातुक्ता प्रत्ययः भवति। चिकीर्षु अत्र क्री धातु सन्नन्त क्रिया अस्ति अत्र कर्तरि उ प्रत्ययः अस्ति अत्र एवं चिकीर्षु अत्र रूपमस्ति कर्तुम् इच्छु चिकीर्षु। एवं व्याकरणानन्तरम् इदानीं पदार्थं पश्यामः। भारत हे भरतकुल श्रेष्ठ इदानीम् अत्र भारत संबोधन अर्जुनाय अस्ति भरतवंशीयः अर्जुनः भरतकुलोद्भवः उत्पन्नः इति भारत भरत भारत अविद्वांसः अविद्वांसः इत्युक्ते ये संसार ये तत्र एवं तो आस्तिकाः सन्ति भगवता सत्तां स्वीकुर्वन्ति परन्तु ते सांसारिक विषयेषु रममाणा संसार एव सर्वमस्ति इति अवगच्छन्तः इति चिन्तयन्तः यत्किमपि कर्म कुर्वन्ति तत्सर्वं कर्म अविद्वांसः अविद्वांसः अज्ञानिनः सक्ता अज्ञानिनः केवलं सांसारिक विषयेषु लग्ना ये सन्ति एवं तेषाम् आस्तिक भावः अस्ति परन्तु सांसारिक विषये लग्ना संसारमेव सर्वं चिन्तयन्ति इति कर्मणि सक्ताः कार्येषु सांसारिक विषयेषु आकृष्टाः आसक्ताः कर्तव्ये आसक्ताः यथा कुर्वन्ति यथा आचरणं कुर्वन्ति यथा पालनं कुर्वन्ति तथा विद्वान् असक्ता तेनैव प्रकारेण यः विद्वान् अस्ति ये तत्त्ववेत्तः यः अस्ति भगवता सत्तां स्वीकरोति भगवदर्पणं कृत्वा सर्वं कार्यं सम्पादयति सर्वमपि कार्यं भगवत् त्वदीयं वस्तु भगवन्
तुभ्यमेव समर्पये। एवं तस्मिन् भाववती स विद्वान् असक्तः लोक संग्रहं चिकीर्षु। लोक संग्रहस्य भावनया यः मनुष्यः तत्त्वं जानाति, तत्त्ववेत्ता अस्ति, विद्वान् अस्ति, सः यत्किमपि करोति भगवदर्पण बुद्ध्या एव करोति, तेनापि तस्य लोक संग्रह तु भवति एव। यथा कर्मणैव संसिद्धिमास्थिता जनकादयः लोक संग्रहमेव भी संपश्यन् कर्तुमर्हसि, तेन स्वाभाविक रूपेण लोक संग्रह भवति एव। अतः विद्वान् तथा कुर्यात् इति अभिप्रायः अस्ति। अत्र हि अर्जुन कर्मणि असक्ताः अज्ञानिनः यथा कर्म आचरन्ति, सांसारिक विषयेषु आकृष्टाः, सांसारिक विषयाणां तत्र आनन्दानुभूति इत्येव सर्वम् इति चिन्तयन्तः ये सन्ति अज्ञानिनः, तथा यथा कर्तव्य कर्मणाम् आचरणं कुर्वन्ति तेनैव प्रकारेण अनासक्तः अपि सांसारिक विषयेषु अनासक्त भावेन निष्काम भावनया लोकोपकार भावनया विद्वान् कर्म आचरेत। विद्वान् कर्तव्यस्य कर्मणा पालनं कुर्यात् इति अभिप्रायः। अर्थात भाषायां किमस्ति, हे भरत, हे अर्जुन, कर्म में आसक्त, कर्मणि आसक्तः, कर्म में जो आसक्त हैं, जो जिनका भगवान प्रति शुभ कर्म में श्रद्धा है, परंतु वे सब संसार में ही सब कुछ, ये संसार ही आनंद देने वाला ऐसा जिनके मन में है, वो अज्ञानी जन जिस प्रकार कर्म करते हुए आसक्ति रहित जिस प्रकार कर्म करते हैं, सांसारिक विशेष आनंदानुभूति आनंदा हस्ति इत्येव ते अवगच्छन्ति, तत्तेनैव प्रकारेण विद्वान तत्वज्ञ महापुरुष लोक संग्रह करना चाहते हुए उसी प्रकार से अपने कर्तव्य का पालन करे, यही मेरा निर्देश है। स्पष्टम जी? हरिओम जी। ओम स्पष्टम महोदय। हाँ, न बुद्धिभेदं जनयेत् अज्ञानां कर्म संगेनां योषयेत सर्वकर्माणि विद्वान् युक्तः समाचरन्। न बुद्धिभेदं जनयेत् न बुद्धिभेदं जनयेत् अज्ञानां कर्म संगेनां योषयेत सर्वकर्माणि विद्वान् युक्तः समाचरन्। न बुद्धिभेदं जनयेत, पदच्छेदः, जनयेत कारस्य दकारः सरसि, अज्ञानां कर्म संगीनां योषयेत सर्वकर्माणि विद्वान् युक्तः समाचरन्। एवं पदच्छेदः अस्ति व्याकरणंशः, अत्र संधि विच्छेदः कुत्रापि जनयेत अज्ञानम् अत्रैव अस्ति, अन्यत्र तु सर्वत्र संयोगः अस्ति। योषयेत सर्वकर्माणि अत्र अस्ति। एवं समस्त पद दृष्ट्या अस्ति अत्र बुद्धिभेदं, बुद्धेः भेदं, बुद्धिभेदं, बुद्धे अत्र षष्ठी विभक्ति अस्ति, अतः षष्ठी तत्पुरुष समासः। कर्म संगीनां, कर्मणि संगः, कर्म संगः, कर्मणि अत्र सप्तमी विभक्ति अस्ति, सप्तमी तत्पुरुष समासः। कर्म संगः येषां येषु वा अस्ति इति कर्म संगिनः, तेषाम्। एवं कर्म संगी तस्य व्युत्पत्ति अपि अस्ति, कर्म संग तेनसा मतुवर्थे इनि प्रत्ययः, तेन भवति कर्म संगी। पुनः षष्ठी विभक्ति बहुवचन रूपं भवति कर्म संगीनां। कर्मणि संगः, कर्म संगः सप्तमी तत्पुरुषति, कर्मणि येषु येषां वा अस्ति इति कर्म संगीनः। अन्य पद प्रधानमपि अस्ति अत्र, कर्मणि संगः येषां येषु वा कर्म संगी, कर्म संगीनः तेषाम्, अत्र कदाचित् बहुब्रीहि समासः अपि अस्ति। अज्ञानां जानन्ति इति अज्ञाः, नाज्ञाः अज्ञाः, न जानन्ति इति अज्ञा। पुनः षष्ठी व्यक्ति बहुवचने अज्ञानाम् अस्ति, अत्र नय बहुब्रीहि समासः अस्ति। एवं सर्वकर्माणि, सर्वाणि कर्माणि, सर्वकर्माणि कर्मधारे समासः अस्ति अत्र।
पुनः युक्तः अत्र कृदन्त रूपम् अस्ति तत् युज धातुक्तः प्रत्ययः अस्ति अत्र। एवमेव समाचरन् समो उपसर्ग आ उपसर्ग चर धातु क्षत्रि प्रत्ययः अस्ति अत्र आचरन् सम आंग चर क्षत्रि तेन भवति समाचरन् आचरणं कुर्वन् सम्यक् आचरणं कुर्वन् इति अभिप्रायः। एवं व्याकरणं च अस्ति अत्र। अन्वयः युक्तः विद्वान् कर्म समाचरन् कर्म संगीनां अज्ञानां बुद्धिभेदं न जनयेत् सर्वकर्माणि योषयेत्। पुनः अन्वयम् एकवारं पश्यामः। युक्तः विद्वान् कर्म समाचरन् कर्म संगीनां अज्ञानां बुद्धिभेदं न जनयेत् सर्वकर्माणि योषयेत् इति अन्वयक्रमः अस्ति। पदार्थं पश्यामः इदानीं। युक्तः युक्तः इत्युक्ते यः परमात्म तत्व विषयं जानाति परमात्मनि लीनः लग्नः अस्ति ब्रह्म तत्वं जानाति तादृशः पुरुषः विद्वान् ज्ञानी कर्म संगीनां ये सांसारिक विषयेषु आकृष्टा कर्म संगीनां कर्मासक्तानां येषां कर्मसु आसक्ति अस्ति निष्काम भावना नास्ति तादृशानाम् अज्ञानाम् अपंडितानां बुद्धिभेदं बुद्धिभेदम् इत्युक्ते संशयं संदेहं न जनयेत् ये यथा कुर्वन्तः सन्ति तत्र ते तथा कुर्युः इति तेषां स्वभाव कारणात् ते तथा कुर्वन्तः सन्ति तत्र तेषां कर्मणि तत्र ये यथा कुर्वन्तः सन्ति तत्र सन्देहः न उत्पादनीयः। पुनः किं करणीयं सन्देहं न जनयेत् न उत्पादयेत् सर्वकर्माणि सकल कर्माणि समाचरन् सकल कर्मणां सकल स्वयं यः विद्वान् अस्ति सः स्वयं सकल कर्तव्यानां पालनं सम्यक् कुर्वन् सम्यक् सकल कर्मणाम् आचरणं कुर्वन् तेषां द्वारापि तथा कारयितुं जोषयेत् इत्युक्ते ते तान् अपि तथा कर्तुं प्रेरयेत्। परन्तु ये यथा कुर्वन्तः सन्ति स्वस्य कर्म द्वारा ते एतत् न करणीयं तत् न करणीयम् एतत् सम्यक् नास्ति तादृशं किमपि तत्र यतोहि तेषां स्वभाव कर्म स्वभाव तादृशमस्ति ये यथा कुर्वन्तः सन्ति तत्र तेन संशयोत्पादनं न कर्तव्यं तेषां बुद्धौ तत्र कश्चन सन्देहः न समुत्पादनीयः अन्यथा ते यत् पारगं यतोहि मनुष्याणां भगवता कृष्णेन अग्रे उक्तमस्ति मनुष्याणां शास्त्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन् मां वेत्ति तत्त्वतः। अतः यदि कश्चित् सकाम भावेन सांसारिक कर्माणि करोति तथापि सः यत्किमपि कुर्वन् अस्ति वयं तत्र तस्य स्वभाव कारणतः तत्र बहु किमपि परिवर्तनम् आनेतुं न शक्नुमः। तथा विद्वषः यः विद्वान् अस्ति स तथा न कुर्यात् तस्य मनसि तादृशी भावना न समुत्पादयेत् यत् कर्म सः कुर्वन् अस्ति ततः अपि सः पतितः भवेत् तन्निमित्तं तस्य मनसि तादृशी भावना न समुत्पादनीया स्वस्य आचरणेन स्वस्य कर्तव्य पालनेन स्वकर्तव्य निष्ठया सप्रेरणीया इति अभिप्रायः एतस्मिन् श्लोके अस्ति। अर्थात् तात्पर्यं किमस्ति ज्ञानी यः बुद्धिमान् अस्ति कर्मासक्तानाम् अभिजुषाणां सांसारिक विषयाः सन्ति तत्र कर्मणि आसक्ति अस्ति सकाम कर्मकाः ये सन्ति सकाम कर्माणि कुर्वन्ति ये तेषाम् अभिजुषाणां पण्डितानां भ्रान्ति न उत्पादयेत् यतोहि तेषां स्वभाव कारणतः तत्र भ्रान्ति उत्पाद्यते चेत् ते स्वकर्तव्य कर्मणः च्युताः भवन्ति। अतः स्वयं सत्कर्याणि कुर्वन् स्वयं श्रेष्ठ मार्गस्य अनुसरणं कुर्वन् तद्वारा स्वस्य आचरणेन तान् अपि तथा कर्तुं प्रेरयेत्। परन्तु वक्तव्यं तेन किमपि पंडितेन जब विद्वान् अस्ति या तत्त्ववेत्ता अस्ति सः किमपि
तत्र सो आचरण द्वारा सिद्धं कुर्यात् यत् एतत् कर्म श्रेष्ठमस्ति इति अभिप्रायः एतस्मिन् श्लोके अस्ति। अर्थात् युक्तः सः विद्वान तत्वज्ञ महापुरुषः यह अस्ति कर्म संगीनाम कर्मों में आसक्ति रखने वाले जो लोग हैं अज्ञानी मनुष्यों की बुद्धि में बुद्धि भेदम न जनेत, बुद्धि में किसी भी प्रकार की तत्र भ्रम पैदा न करे, क्योंकि भ्रम पैदा करने से वे अपने कर्तव्य कर्म से भी च्युत हो सकते हैं। स्वकर्माणि समस्त कर्मों को समाचरण सम्यक रूपेण आचरण अच्छी तरह से आचरण करता हुआ उनके भी वैसे कर्तव्य वैसे कर्म करने के लिए उनको प्रेरित करे, ऐसा एवं अभिप्रायः एतस्मिन् श्लोके अस्ति। स्पष्टं जी? आम् महोदय। अस्तु जी। अग्रिमः श्लोकः 27तमः श्लोकः। प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते। किं प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ताहमिति मन्यते। प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढ आत्मा। अत्र दीर्घ संधि अस्ति। कर्ता अहम इति अत्र संयोगः अस्ति। कर्ता अहम अत्र दीर्घ संधि अस्ति। अहम इति अत्र संयोगः अस्ति। कर्ता अहम इति मन्यते। एवं पदच्छेदः अस्ति। अत्र कर्ता अहम अत्र दीर्घ संधि अस्ति। अन्यत्र संधि पदम कुत्रापि विमूढात्मा अत्र अस्ति। विमूढ आत्मा दीर्घ संधि अत्रापि अस्ति। समस्त पद दृष्टि अस्ति। अत्र अहंकार विमूढात्मा अहंकारेण विमूढः अहंकार विमूढः अहम करोमि इति अहंकारः अहंकारेण विमूढः अहंकार विमूढः तृतीय तत्पुरुष समासः अस्ति। अहंकार विमूढः आत्मा यस्य सः। अत्र अन्य पद प्राधान्यम् अस्ति। अन्य पद प्राधान्यम् इति कारणात् अत्र बहुव्रीहि समासः अस्ति। एवं कृदन्त रूपम् अस्ति प्रकृति। प्रकृतेः प्रौत्सर्गी धातु तिन् प्रत्ययेन भवति प्रकृति। क्रियमाणानि क्रियमाण क्रि धातु अत्र कर्मणि शानच् प्रत्यय अस्ति। क्रियमाण क्रि धातु तत्र आत्मनेपदी तथा परस्मैपदी उभयपदी अस्ति। अतः अत्र कर्मणि अस्ति। अत्र क्रि धातु लट् लकार पुनः शानच् प्रत्ययः तत्र क्रियमाण क्रियमाणानि नपुंसके भवति। क्रियमाण इति रूपं भवति। पुनः त्रिषु लिङ्गेषु रूपाणि भवन्ति तस्य शानच् प्रत्ययान्त रूपाणि। अत्र क्रियमाणं क्रियमाणे क्रियमाणानि इति बहुवचने अस्ति। सर्वशः एतत् तद्धितान्तं रूपम् अस्ति। सर्व तेन शश प्रत्ययः अस्ति। अत्र तेन स सर्वशः इति तत्र रूपसिद्धिः भवति। एवं अत्र व्याकरणांशः अस्ति। इदानीम् अन्वयः अहंकार विमूढात्मा प्रकृतेः गुणैः सर्वशः क्रियमाणानि कर्माणि कर्ता अहम इति मन्यते। पुनः अन्वयः अहंकार विमूढात्मा प्रकृतेः गुणैः सर्वशः क्रियमाणानि कर्माणि कर्ता अहम इति मन्यते। एवं अन्वय क्रमः अस्ति अत्र। इदानीं पदार्थं पश्यामः।
अहंकार विमूढ़ात्मा, अहंकारेण विमूढ़ा आत्मा यस्य सः, अर्थात यस्य मनसि अहंकारस्य भावना अस्ति, अहंकार विवश आत्मा अस्ति यः, अहंकारे पतितः अस्ति यः सः प्रकृतेः स्वभावस्य, दैवी हि एषा गुणमयी मम माया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतां तरन्ति ते, एषा संसारः, एषा प्रकृति, तत्र किं किम् अस्ति, तत्र तु पञ्चतत्त्वानि अपि सन्ति, गुणत्रयमपि अस्ति, सत्त्वगुण रजोगुण तमोगुण, अत्र गुणैः इति अभिप्रायः कः अस्ति, अत्र गुणत्रयं, दैवी एषा गुणमयी, पुनः अस्माकं शरीरे पञ्चकर्मेन्द्रियाणि पञ्चज्ञानेन्द्रियाणि अपि सन्ति, पुनः तेषाम् इन्द्रियाणां तत्र विषयाः अपि सन्ति, शब्द स्पर्श रूप रस गन्ध इत्यादि अपि अस्ति, अतः प्रकृते स्वभावस्य गुणैः, गुणैः इत्युक्ते देह इन्द्रियादिभिः विकारैः, सत्वरजतम गुण इत्यादि विकारैः सर्वशः सर्वप्रकारेण क्रियमाणानि विधीयमानानि कर्माणि, कर्म कर्मणि कर्माणि, कर्ता आचरिता आचरणकर्ता अहम इति, अहमेव इति मन्यते चिन्तयति, यद्यपि तत्र एतत्तु सर्वं विकारयुक्तम् अस्ति, य अहम अस्ति तत्तु सूक्ष्म तत्त्वम् अस्ति, अहम कश्चित् आत्मना एव तत्र भावः अस्ति, परन्तु तत्र आत्मतत्त्वं तु परमतत्त्वम् अस्ति, परन्तु तत्र यदा सः तत् परमतत्त्वं यदा सांसारिक विषयैः सह संयुक्त वयं चिन्तयामः तदा अस्माकं चिन्तनम् एतद् भवति यत् एतत् सर्वं तु अहमेव कुर्वन् अस्मि इति भावना भवति। वस्तुतः तत्र यः तत्त्वज्ञानी अस्ति स तथा न चिन्तयति एव, अतः अभिप्रायः कः अस्ति, यत्र देहादि इन्द्रियादयः सर्वेपि प्रकृतेः विकारभूताः सन्ति, एतत् शरीरं वयं जानीमः, न तत्र न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूय जो नित्य शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे, आत्मतत्त्वं तु सर्वदा परमतत्त्वम् अस्ति, चेतनत्वम् अस्ति, परन्तु देहादि इन्द्रियाः देहादयः अस्माकं शरीरं सर्वेपि प्रकृतेः विकारभूताः, पंचतत्त्वं निर्मितं शरीरं, पुनः अत्र मन किम् अत्र इन्द्रियाणि यानि अपि सन्ति तानि सर्वे ते एव कर्माणि कुर्वन्ति इति तु इति आत्मा, आत्मा तु केवलं द्रष्टा अस्ति, पुनः अयम् आत्मा तु प्रकृतिजन्येन अहंकारेण युक्तः, तत्र तस्य एकः सूक्ष्म शरीरे तत्र मन बुद्धि चित्त अहंकार, अहंकार इति आत्मतत्त्वस्य एकः भावः अस्ति, परन्तु यदा स भावः निर्गतः भवति तदा एव निष्काम भावना तत्र जीवने भवति एव, तत्र तदा यदि निष्काम भावना न भवति तदा एव सः मनुष्यः किम् अहंकारेण युक्तः भवति, तदा अहमेव सर्वेषां कर्मणां कर्ता इति आत्मानमेव चिन्तयति, यत्किमपि कुर्वन् अस्मि अहमेव कुर्वन् अस्मि इति, अर्थात् कः अभिप्रायः, कर्माणि प्रकृतेः क्रियमाणानि कर्माणि, अत्र भगवान कृष्णः ज्ञानी तथा अज्ञानी मध्ये अन्तरमत्र स्पष्टं कुर्वन् अस्ति, यः अज्ञानी अस्ति सः कीदृशः भवति इति, संपूर्ण कर्माणि सर्वसा सब प्रकार से प्रकृति के गुण ही गुण द्वारा क्रियमाणानि सन्ति किए जाते हैं, परंतु अहंकार विमूढ़ात्मा जहाँ अस्ति, यह अहंकारे पतितः अस्ति, अहंकार से मोहित अंतःकरण युक्त अज्ञानी मनुष्य अस्ति, स एव वदति केवलं स एव अहं कुर्वन् अस्मि, अहं कर्ता अस्मि, मया एव सर्वं क्रियते, तत्तो तस्मिन् एव अहंकार विमूढ़ात्मा भवति, स एव एवं चिन्तयति इति भावः एतस्मिन् श्लोके अस्ति। स्पष्टं जी? आम स्पष्टं महोदय। अग्रे 28तमः श्लोकः। तत्त्ववित्तो महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते। तत्त्ववित्
तत्त्वो महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते। पदच्छेदं पश्यामः। तत्त्ववित् तत्त्ववित् तु अत्र संयोगः अस्ति। तत्त्वविद् विद् तकारस्य दकारास्य तत्त्वविद् तु महाबाहो संबोधने अस्ति गुणकर्म विभागयोः गुणाः गुणेषु अत्र विसर्गस्य लोपः अस्ति विसर्गसन्ति वर्तन्ते। अत्र स्थाने अयादेशः पुनः यकार लोपः अस्ति अत्रापि अयादिसन्धिः अस्ति एकार लोपः अस्ति इति मत्वा न सज्जते। एवं अत्र पदच्छेदः अस्ति संधि विच्छेद दृष्ट्या वयं गुणः गुणेषु अत्र विसर्ग लोपः अस्ति वर्तन्त इति अत्र अपि एकारस्य लोपः अस्ति य लोपः ये स्थाने अय पुनः यकार लोपः अस्ति अयादिसन्धि। समस्त पददृष्ट्या गुणकर्म विभागयोः गुणः च कर्म च गुणकर्मणि गुणकर्मणोः विभागः तयोः गुणकर्मणोः विभागः तयोः अत्र षष्ठी तत्पुरुष समासः अस्ति। तत्त्ववित् तत्त्वं वेत्ति इति तत्त्ववित् किं तत्त्वं वेत्ति इति तत्त्ववित् उपपद समासः अस्ति अत्र। एवं मत्वा मन धातो त्व प्रत्ययः अस्ति अत्र। एवं व्याकरणांशः अस्ति अत्र। अन्वयः महाबाहो गुणकर्म विभागयोः तत्त्ववित् तत्त्ववित् तु गुणाः गुणेषु वर्तन्ते इति मत्वा न सज्जते। अन्वयं पुनः पश्यामः। महाबाहो गुणकर्म विभागयोः तत्त्ववित् तु गुणाः गुणेषु वर्तन्ते इति मत्वा न सज्जते इति अन्वयक्रमः। पदार्थं पश्यामः इदानीं। महाबाहो भगवान कृष्ण अर्जुनस्य कृते संबोधन पदम् अत्र प्रयुक्ते। महाबाहो हे महा अर्जुन गुणकर्म विभागयो चक्षुआदीनाम् इन्द्रियाणां दर्शनादीनां च क्रियाणां विभागयोः अत्र श्रोत्रं चक्षु श्रोत्रं त्वक् चक्षु जिह्वा नासिका चैव एतानि अस्माकं पंच कर्मेन्द्रियाणि सन्ति एवं पंच ज्ञानेन्द्रियाणि सन्ति। पुनः तत्र अहंकार मन बुद्धि चित्त सूक्ष्म शरीरमपि अस्ति। एवं पुनः इंद्रियाणां विषयाः अपि सन्ति। इंद्रियाणां दर्शनादीनां च क्रियाणां विभागः। परन्तु तत्त्ववित्तु यथा तथ्येन ज्ञाता। पुनः गुणाः चक्षुरादीनाम् इन्द्रियाणां पुनः बुद्धि मनश्च गुणेषु शब्दादि रूपेषु वर्तन्ते विद्यन्ते। अर्थात स्व स्वभावानुसारं यस्य यस्य इंद्रियस्य यः यः स्वभावः यादृशा तत्र तत्र तथा तथा वर्तन्ते विद्यन्ते इति अभिप्रायः। इति मत्वा एवं ज्ञात्वा एवं विचिन्त्य यः बुद्ध्या तत्त्ववित् अस्ति यः विद्वान् अस्ति यथा तथ्येन ज्ञाता अस्ति सः न सज्जते आत्मा सक्तो न भवति। सः स सर्वं तत्त्वं जानाति अतः स तत्र बद्धः न भवति एव। स जानाति यत् यस्य यादृशः स्वभावः अस्ति तेन तस्य स्वगुणानुसारं स्वगुणकर्म विभाग अनुसारं तेन करणीयमेव अस्ति इति अभिप्रायः अस्ति अत्र। अर्थात हे महाबाहो श्रोत्र चक्षु आदि ज्ञानेन्द्रियाणि
श्रोत्र चक्षु जिह्वा नासिका चैव एतानि पंच ज्ञानेन्द्रियाणि सन्ति। एवमेव पायुपस्थम हस्तपादम भाग चैव दशमी स्मृता एवं पंचकर्मेन्द्रियाणि बुद्धि मनः प्रकृतिजन्यानि इति गुणाः इति उच्यते। एते सर्वेपि प्रकृतिजन्याः एव सन्ति अस्माकं शरीरे। तानि क्रमेण यानि अस्माकं दर्शन श्रवणादि शब्द रूप रस इत्यादि श्रवणादि वचन स्वीकारादि अहंकारेण संकल्पेन वा प्रवर्तन्ते न कदापि आत्मा एतेषु कर्मसु व्याप्रियते। आत्मा तो स्वतन्त्रः अस्ति, अतः निष्क्रियत्वात् अस्ति सः तु। केवलं यः तत्त्ववेत्ता नास्ति सा एव तत्त्वं जानाति। पूर्वमेव आगतं जो अहंकार अहं कर्ता इति भावना तु तस्य भवति। एवं गुणाः के तेषां क्रिया काः, यस्य यस्य या गुणा तस्य तस्य कः या गुणः अस्ति तस्य क्रिया काः अस्ति इति ज्ञात्वा इति मत्वा आत्मा तेभ्यः विद्यते इति वस्तुस्थितिः विजानाति। सा कदापि शब्द रूप रस आदि दर्शन श्रवणादि चौ ममतां न प्राप्नोति। ममत्वं तत्र तस्य न भवति एव। यः तत्त्ववेत्ता भवति तस्य तादृशी स्थितिः न भवति एव। अर्थात् परंतु ये महाबाहो, हे अर्जुन, गुण और गुण विभाग और कर्म विभाग जो है उसके बारे में जो तत्व को जानने वाला महापुरुष है। यतो हि गुण त्रिविधम अस्ति, कर्म अपि तत्र त्रिविधम अस्ति। अग्रे तत्र गुण कर्म विभाग अग्रे आगमिष्यति, तद् विषये वयम् अग्रे ज्ञास्यामः एव। परन्तु अत्र तत्र गुण कर्म विषये तत्र गुणत्रय विभाग योग इति अध्याय एव अस्ति पूर्णः तत्व। परन्तु तत्त्वं यः जानाति सः संपूर्ण गुणाः गुणेषु वर्तन्ते। जो गुण है, जैसा सत्व गुण है तो सत्व गुणे, रजोगुण स्वभाव अस्ति तो रजोगुण वृत्ति, यदि तमोगुण स्वभाव अस्ति तो तमोगुण प्रवृत्ति। एवं गुणा गुणेषु वर्तन्ते, गुण गुणों में ही वर्तते हैं। ऐसा मानकर जो तत्वविद है, जो ज्ञानी है, वो मनुष्य ऐसा मान करके किसी प्रकार से वो आसक्ति में नहीं पड़ता है, वो आसक्त नहीं होता है। एवं एतस्य श्लोकस्य अभिप्रायः अत्र स्पष्टः। स्पष्टं जी? स्पष्टम्। 29तमः श्लोकः। प्रकृतेः गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नं विन्न विचालयेत्। प्रकृतेः गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नं विन्न विचालयेत्। तत्र पदच्छेदः अस्ति प्रकृतेः। अत्र विसर्गस्य रेफः अस्ति, विसर्गसति। गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् अकृत्स्नविदः। अत्र सन्धिविच्छेदः अस्ति, संयोगः अस्ति। अत्र तान् अकृत्स्नविदः, विसर्गस्य अस्ति अत्र। अकृत्स्नविदः मन्दान् कृत्स्नविद् पुनः अत्र सन्धिविच्छेदः अस्ति। कृत्स्नविद न विचालयेत्। एवं पदच्छेदः अस्ति अत्र। प्रकृतेः गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् अकृत्स्नविदः मन्दान् कृत्स्नविद् न विचालयेत्। एवं पदच्छेदः अस्ति अत्र। संधि विच्छेद दृष्ट्या प्रकृते गुण समूढ़ात्र मया पूर्वमेव उक्तं। प्रकृते गुण समूढ़ात्र विसर्गस्य रेफासि विसर्ग संधि। पुनः तान् अकृत्स्नविदः, अत्रापि विसर्गस्य ओ अस्ति। तान् अत्र तु संयोगः अस्ति। पुनः कृत्स्नविन् अत्र अस्ति कृत्स्नवित् न,
तकारस्य नकारः अस्ति कृत्सन् भिन्न विचालयेत् समस्त पददृष्ट्या गुणसम्मूढाः गुणैः सम्मूढाः गुणसम्मूढाः अत्र तृतीया तत्पुरुषमासः अस्ति गुणकर्मसु गुणानां कर्माणि तेषु गुणानां कर्माणि तेषु गुणकर्मसु षष्ठी तत्पुरुषमासः अस्ति अकृत्स्नवित् अत्र अपि समस्तपदमस्ति कृत्स्नं न वेत्ति कृत्स्नं न वेत्ति कृत्स्नं न वेत्ति इति कृत्स्नवित् पुनः न कृत्स्नवित् नय तत्पुरुषमासः अस्ति अतः अकृत्स्नवित् एवं कृत्स्नं वेत्ति इति कृत्स्नवित् उपपद समासः अस्ति अत्र पुनः नय तत्पुरुषमासः न कृत्स्नवित् इति नय तत्पुरुषमासः अस्ति अत्र कृदन्त रूपम् अस्ति प्रकृति वयं पूर्वमेव ज्ञात्वा आगतवन्तः प्रउपसर्गक्रिया धातुक्तिन् प्रत्ययः अस्ति अत्र सम्मूढाः अत्र क्षम उपसर्ग मूह धातुक्ता प्रत्यय तेन सम्मूढ इति भवति प्रथमा व्यक्ति बहुवचने सम्मूढाः इति रूपं निष्पन्नं भवति शब्द पदं निष्पन्नं भवति अन्वयः प्रकृतेः गुणसम्मूढाः गुणकर्मसु सज्जन्ते प्रकृतेः गुणसम्मूढाः गुणकर्मसु सज्जन्ते अकृत्स्नविद अकृत्स्नविदः मंदान् तान् कृत्स्नवित् न विचालयेत् अन्वयं पुनः पश्यामः प्रकृतेः गुणसम्मूढाः गुणकर्मसु सज्जन्ते अकृत्स्न हरि ओम ध्वनि न आयाति जी हरि ओम जी आया थी ध्वनि तो आया थी कुत्रचित् नेटवर्क समस्या स्यात् तस्य स्थानीय स्तरे मम तु अत्र नेटवर्क समस्या अत्र वाइफाई कारणात् मम नेटवर्क समस्या न भवति एव अस्तु कस्यापि समस्या अस्ति चेत् अग्रे पृष्ठे सरित्वा तत्र पश्यन्तु आगे पीछे होकर के देख लें हाँ किं प्रकृतेः गुणसम्मूढाः गुणकर्मसु सज्जन्ते अकृत्स्नविदः मंदान् तान् कृत्स्नवित् न विचालयेत् इति अन्वयः अस्ति एतस्य श्लोकस्य अत्र बहुगूढार्थकाः श्लोकाः सन्ति वस्तुतः वयं तु किञ्चित् स्थूलम् अवगच्छन्तः स्मः यदि भवन्तः गूढार्थं सर्वं ज्ञातुम् इच्छन्ति तर्हि सम्यक्तया तत्र टीकाय गीतायाः काचित् टीका यथा तत्त्वबोधिनी तत्र रामसुखदासस्य तत्र अस्ति किं नाम साधक संजीवनी इत्यादि सम्यक् गीतायाः पुस्तकं स्वीकृत्य तत्र विशदरूपेण तत्र व्याख्या लिखिता अस्ति अस्तु इदानीम् एतस्य तत्र पश्यामः पदार्थं पश्यामः प्रकृतेः प्रकृति कीदृशी अस्ति त्रिगुणमयी अस्ति प्रकृतेः त्रिगुणात्मिकायाः मायायाः षष्ठी तत्पुरुषमास षष्ठी व्यक्ति अस्ति अत्र प्रकृति प्रकृतेः अत्र त्रिगुणमयी दैवी एषा गुणमयी त्रिगुणमयी अस्ति सत्व स्वाभाविक स्वभाव रूपेण तत्र गुणत्रयं सर्वत्र सृष्टि एषा त्रिगुणमयी अस्ति तथैव अस्माकं तत्र बुद्धि अपि त्रिगुणमयी भवति अस्माकं ज्ञानमपि त्रिगुणमयं भवति संसारस्य सर्वत्र तत्र गुण सत्वरजतम तत्र सर्वत्र विद्यमानम् अस्ति यतः प्रकृतेः त्रिगुणात्मिकाया मायायाः गुणसम्मूढाः गुणाः के सन्ति तेव सत्वरजतम इत्यादि गुणसम्मूढाः गुणकर्मसु प्रकृतिभागमपि आत्मत्वेन परिकल्पयन्तः यथा यस्य स्वभावः सत्वगुणयुक्तः अस्ति सत्वभावयुक्तः
सात्विक वृत्ति विशेषस्य पुनः तस्य कथम सत्वगुणयुक्तस्य कीदृशा आचरणं भवति तत्सर्वं गुणत्रय विभागयोग तत्र अग्रे अध्यायः यदा आगमिष्यति तत्र वयं स्पष्टं तत्र ज्ञास्यामः। एवं गुणकर्मसु चक्षु आदि इन्द्रियाणां दर्शनादि विषयेषु च दर्शनादिषु क्रियासु च अस्माकम् इन्द्रियाणां तत्र यानि कार्याणि क्रियाः सन्ति तत्र क्रियासु सज्जन्ते आसक्ताः भवन्ति। प्रकृते गुणसमूढा गुणकर्मसु सज्जन्ते इत्युक्ते आसक्ताः तत्र भवन्ति। अर्थात् सांसारिक विषयेषु इन्द्रियाणां विषयेषु तेषाम् आसक्ति भवत्येव, परन्तु अकृत्स्नविदः इत्युक्ते अज्ञानिनः मन्दान्तान् तादृशाः के सन्ति एतादृशाः जनाः अकृत्स्नविदाः सन्ति। अकृत्स्नविदा इत्युक्ते अज्ञानिना यद्यपि तेषां तत्र अस्मादृशा एव व्यवहारः परन्तु तेषां तत्र गुणकर्म कारणात् तेषां गुणकर्म प्रकृति स्वभावः तत्र गुणः कः प्रभावी गुणः अस्ति तत्र सत्वगुणस्य प्रभावादिका अस्ति वा रजोगुणस्य प्रभावादिका अस्ति वा तमोगुणस्य तस्य प्रभाववृत्तिः अस्ति। एवं अकृत्स्नविदाः मन्दान्तान् अकृत्स्नविदाः तादृशान् अज्ञानिनः मन्दान् मूढान् तान् तादृशान् कृत्स्नवित् या ज्ञानी अस्ति या तत्त्ववेत्ता अस्ति या तत्त्वं जानाति सः न विचालयेत् तान् स्वस्य कर्तव्यात् विच्युतं न कुर्यात्। अभिप्रायः कः अस्ति यस्य यादृशः स्वभावः अस्ति स तादृशं कर्म करिष्यति एव। अतः यदि कश्चन तत्त्वज्ञानी तस्य कर्मणि तत्र यः यादृशं कर्म करोति तर्हि सः कदाचित् स्वकर्तव्यात् च्युता न भवेत्। अतः तस्य तत्र भ्रमः न उत्पादनीयः। पूर्वमपि आगतमस्ति आगतः श्लोकः यत्र स्वस्य श्रेष्ठ कर्म द्वारा आत्मना उदाहरणं यथा भगवता कृष्णेन आत्म उदाहरणं दत्त्वा तत्र कथितं यत् न कुर्यां कर्म चेदहम् उपहन्यामिमाः प्रजा। अतः स्वस्य उदाहरणेन तु किञ्चित् तत्र स्व उदाहरणं दत्त्वा स्वस्य कर्तव्य पालनेन तत्र किमपि कर्तुं शक्यते परन्तु स एवं किमपि कथयित्वा उक्त्वा तस्य स्वस्य तस्य कर्तव्यात् च्युतं न कुर्यात् तत् तस्य भ्रमं न उत्पादयेत् इति अभिप्रायः अस्ति। अर्थात् प्रकृतेः गुणैः सत्त्वादि यानी सत्त्व रज तम गुण इत्यादि सन्ति तैः गुणैः तद्भागभूतम् इन्द्रियादिकं च आत्मत्वेन परिकल्प्य तेषाम् इन्द्रियादीनां दर्शन श्रवणादौ क्रियायां प्रवर्तन्ते। यादृशा यस्य स्वभावः गुण तत्र सत्त्वगुण रजो गुणानां तत्र कारणात् तस्य तादृशी वृत्तिः अस्ति तत्र तस्य क्रियायां तस्य तादृशी एव प्रवृत्तिः भवति। वस्तुतः ते तु मूढाः सन्ति परन्तु तथापि तथा प्रवृत्तान् जनान् तादृशं कार्यं कर्म कुर्वतां जनानां कृते किं कः निर्देशः भगवता दत्तः तथापि प्रवृत्तान् तान् ज्ञानी न कदापि तेषां तैः यत् क्रियते ततः न विचालयेत्। यतोहि यः यत्किमपि कुर्वन् अस्ति तस्य स्वभाव कारणात् एव कुर्वन् अस्ति। स्वभावो मूर्धनि वर्तते। स्वभावः तादृशः तस्य गुण इत्यादि कारणात् तथा स्थितिः तस्य अस्ति। अतः तत्र किं करणीयमस्ति तथा भगवता उक्तं यत् प्रकृतिजन्य प्रकृतेः प्रकृति के कारण से गुण समूढ़ा। हरिओम हरिओम जी ध्वनि न श्रूयते महोदय। ध्वनि न श्रूयते तर्हि अहं वदन्नस्मि यत् तत्र इदानीं तु आयाति न वा? इदानीम् आयाति आयाति महोदय। अस्तु। प्रकृतिजन्य गुण समूढ़ा गुणों से अत्यंत मोहित हुए गुणाकृष्टाः अज्ञानिनः
गुण कर्मसु, गुणों और कर्मों में सज्जनते आसक्ता भवन्ति, गुण और कर्म में आसक्त, क्योंकि उनका वैसा स्वभाव है इसलिए वो वहां पर आसक्त होते हैं। पुनः अकृष्ण विदः, उन पूर्णतया वे ना समझने वाले हैं, क्योंकि उनका स्वभाव जिस प्रकार की वृत्ति है, जिस जो गुण है उस कारण से जो उनकी वृत्ति है उस कारण से वो समझने वाले नहीं हैं। कि मंदान, उन मंद बुद्धि अज्ञानियों को, कृष्णविद, यह जानने वाला है, तत्ववेता है, वो उनको उनके कर्म से विचलित न करे, क्योंकि गुण कर्म के स्वभाव के कारण से उनको वैसा करना ही है। अतः एवं भगवता कृष्णेन तत्र निर्दिष्टम। स्पष्टम जी? स्पष्टं महोदय। 53 श्लोकः। इदानीं भगवान कृष्णः अग्रे एवं सर्वम् एतत् उक्त्वा अग्रे भगवान कृष्ण वदति, यदि मनुष्यः तत्र कर्म फलम यदस्ति तस्य आसक्तितः निरासक्ता, यदि कर्म फलम यद कर्म कर्म कर्मणः फलात् निरासक्तिम् इच्छति तदा तेन किं करणीयम्? अनासक्त भावः यदि मनुष्येण स्वस्य जीवने पालनीयः तदा तेन किं करणीयमस्ति, अर्थात कर्म फल की आसक्ति से छूटने के लिए क्या करना चाहिए? यद्यपि संसारिका वयम कर्म फल में आसक्ति रहती है, परंतु भगवान कृष्ण यहाँ कर्म फल में आसक्त न हो इस प्रकार से भी मार्ग बता रहे हैं। आगे किस प्रकार का मार्ग बता रहे हैं? अपने बदती मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्म चेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्म चेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। विगतज्वरः। पुनः एक बार श्लोकं वदन्नस्मि। मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्म चेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः। एतस्य पदच्छेदः कथमस्ति? मयि सर्वाणि कर्माणि सन्न्यस्य अध्यात्म चेतसा, अत्र दीर्घ संधि अस्ति। निराशीः, अत्र विसर्गः अस्ति। निराशीः निर्ममाः, विसर्गस्य रेफा उपरि गतः अस्ति। भूत्वा युध्यस्व विगतज्वरः। मयि सर्वाणि कर्माणि सन्न्यस्य अध्यात्म चेतसा निराशीः निर्ममाः भूत्वा युध्यस्व विगतज्वराः। एवं अत्र पदच्छेदः अस्ति। संधि विच्छेद मया पूर्वमेव सूचितं। सन्न्यस्याध्यात्म चेतसा, अत्र सन्न्यस्य अध्यात्म चेतसा दीर्घ संधि अस्ति। निराशीर्निर्मम, अत्र विसर्गस्य रेफा अस्ति। निर्ममो भूत्वा, अत्र विसर्गस्य ओ अस्ति। समासः यत्र अध्यात्म चेतसा आत्मनि इति अध्यात्मम्। पूर्वं तु अध्यात्मम् आत्मनि इति, अत्र अव्ययीभाव समासः अस्ति। अध्यात्मम् आत्मनि इति एतस्य तत्र विग्रहः अस्ति। पुनः अध्यात्मं चेतः, अध्यात्मनि चेतः, अध्यात्मनि चेतः, अत्र सप्तमी तत्पुरुष समासः अस्ति। अध्यात्म चेतसा, अध्यात्मनि चेतः, अध्यात्म चेतः, अध्यात्म चेतसा,
चेता तत्र तृतीय व्यक्ति एकवचन से रूपम अस्ति चेतसा। विगत ज्वरा विगतः ज्वरः यस्मात् सः बहुब्रीहि समासः अस्ति। विगतः ज्वरः यस्मात् सः अन्य पदस्य प्रधानता अत्र अतः बहुब्रीहि समासः अस्ति। एवमेव निराशीः निर्गता आशीः यस्मात् सः निराशीः। निराशीः इत्युक्ते कामः निष्कामः। निर्गता आशीः यस्मात् सः बहुब्रीहि समासः चेत्रपि। संन्यस्य एतत् कृदन्त रूपमस्ति। सम उपसर्ग नि उपसर्ग अस धातु सम नि अस् पुनः तेन भवति ल्यप् प्रत्ययः कृदन्त रूपं तेन भवति संन्यस्य। सम उपसर्ग नि उपसर्ग अस धातु ल्यप् प्रत्यय संन्यस्य। संन्यस्य इत्युक्त्वा तत्र भवति समर्पणं कृत्वा सम्यक् समर्पणं कृत्वा इति अभिप्रायः भवति संन्यस्य। भवतु इदानीम् अन्वयं पश्यामः। अध्यात्मचेतसा सर्वाणि कर्माणि मयि संन्यस्य निराशीः निर्ममाः विगतज्वराः भूत्वा युध्यस्व। पुनः अध्यात्म चेतसा सर्वाणि कर्माणि मयि संन्यस्य निराशीः निर्ममाः विगतज्वराः भूत्वा युध्यस्व। इदानीं भगवान् कृष्ण अत्र निरासक्त भावना कथं जीवने आगच्छेत् तन्निमित्तम् एतस्मिन् श्लोके वदन्नस्ति। अर्थात् अध्यात्म चेतसा इत्युक्ते आत्मनिष्ठ मनसा तात्विक गुणयुक्ता सर्वाणि संपूर्णानि कर्माणि कार्याणि कर्तव्यानि मयि मयि इत्युक्ते भगवती ईश्वरे। अत्र भगवान् कृष्ण आत्मनः कृते वदति मयि इत्युक्ते भगवती ईश्वरे संन्यस्य सम्यक् रूपेण समर्पणं कृत्वा निराशीः निष्कामः निर्ममः ममता शून्यः विगतज्वरः सांसारिक ज्वरः ममता अहंता एतत् सर्वं यदस्ति ततः मुक्तः भूत्वा विगत भयः भूत्वा स्थित्वा युध्यस्व युद्धं कुरु इत्युक्ते स्वस्य कर्तव्यस्य कर्मणा पालनं कुरु इति अभिप्रायः। अर्थात् अत्र भगवान् कृष्णः अर्जुनं वदति यद् भवान् आत्मनि एव मनः स्थापयन् सर्वाणि कार्याणि त्वदीयं वस्तु गोविन्द तुभ्यमेव समर्पय। ईशावास्यमिदं सर्वं यत्किं जगत्यां जगत् तेन त्यक्तेन भुञ्जीथा मा गृधा कस्यचित् धनं कठोपनिषदः मन्त्रः एषः ईशोपनिषदः। एवं यत् ईशा अत्र संसारे यत्किमपि अस्ति तत्सर्वमपि ईश्वर दत्तमस्ति भगवता दत्तमस्ति। अतः तस्य उपभोगः करणीयः परन्तु भगवत् समर्पण बुद्ध्या एव करणीयः इति। यदा सर्वमपि एवं आत्मनि मनः स्थापयन् सर्वकर्माणि सर्वाणि कार्याणि भगवते समर्पणं कृत्वा आशारहितः ममतारहितः ममता शून्यः भयरहितः सांसारिक विषयाणाम् आकर्षणम् एक प्रकारस्य ज्वरः इव अस्ति। सांसारिक विषयान् विगत भयः सांसारिक विषयेषु मम कर्तव्यम् एतत् सर्वम् अस्ति एतत् ततः अतः कुर्वन् अस्ति इति मत्वा विगत भयः भूत्वा युद्धं करोतु
स्वस्य कर्तव्यस्य पालनं करोतु तेन भवतः कल्याणं भविष्यति इति अभिप्रायः एतस्मिन् श्लोके अस्ति इति। अतः विवेकवती बुद्धि के द्वारा अध्यात्म चेतसा सर्वाणि कार्याणि सभी कर्तव्यों को मयि अर्थात भगवती भगवत अर्पण करते हुए निराशी ही कामना रहित होकर के और ममता रहित होकर के ये अहंता अहंता ममता एतत् सर्वमपि संसारिक संताप एव तु सन्ति एतत् सर्वं ताप संताप एव संतापान् त्यक्त्वा विगतवरः भूत्वा संतापरहिता भूत्वा युध्यस्व युद्धरूपं यत् भवतः कर्तव्यं कर्म अस्ति तस्य पालनं कुरु इति अभिप्रायः। स्पष्टं जी? आम स्पष्टं महोदय। स्पष्ट। अग्रे 31तमः श्लोकः। ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढास्तान् विद्धि नष्टान् चेतसः। ये त्वेतदभ्यसूयन्तो 31तमः श्लोकः। ये मे मतमिदं नित्यम् अनुतिष्ठन्ति क्षम्यतां सत्यं। ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः। पदच्छेदः। ये मे मतम् इदं नित्यम् अनुतिष्ठन्ति संयोगः अस्ति अत्र मानवाः श्रद्धावन्तः अनसूयन्तः। श्रद्धावन्तः अत्र विसर्गस्य ओ अस्ति एवं अत्र अकारस्य पूर्वरूपम् अस्ति। अनसूयन्तः अत्रापि विसर्गस्य ओ अस्ति। मुच्यन्ते ते अपि अत्र अकारस्य पूर्वरूपम् अस्ति अतः ते अपि कर्मभिः एवं पदच्छेदः अस्ति। संधि विच्छेद दृष्ट्या मया सूचितमेव। श्रद्धावन्तः अनसूयन्तः विसर्गस्य रेफा उकार गुणः अस्ति अत्र। अनुसूयन्तो अत्रापि विसर्गस्य रेफा उकार गुणः अस्ति। ते अत्र पूर्वरूपम् अस्ति। असूयन्तः अत्र असू धातु अस्ति। असूयति असूया का भवति यः गुणेषु दोषान् पश्यति। गुणेषु दोषस्य भावना एव असूया भवति। एवं असूयन्ता अत्र असू धातु शत्रुप्रत्यय असूयन् पुनः प्रथम व्यक्ति भवति असूयन् असूयन्तौ असूयन्तः इति रूपाणि भवन्ति। श्रद्धावन्तः एवमेव श्रद्धा तेन सह मतु प्रत्ययः अस्ति अत्र तेन भवति श्रद्धावान् पुनः श्रद्धावन्तौ श्रद्धावन्तः प्रथम व्यक्ति बहुवचने रूपं श्रद्धावन्तः। एवं व्याकरणञ्च अस्ति अत्र। इदानीम् अन्वयः। ये मानवाः मे इदं मतं नित्यम् अनुतिष्ठन्ति अनसूयन्तः श्रद्धावन्तः ते अपि कर्मभिः उच्यन्ते। अन्वयं पुनः पश्यामः। ये मानवाः मे इदं मतं नित्यम् अनुतिष्ठन्ति अनसूयन्तः श्रद्धावन्तः ते अपि कर्मभिः मुच्यन्ते। ध्वनि सर्वैः श्रूयते जी? हरि ओम जी। श्रूयते महोदय। अस्तु। हाँ अन्वय। इदानीं पदार्थः। ये मानवाः ये मनुष्याः मे इदं मतं पूर्वं यदुक्तमस्ति सर्वं यद् मया पूर्वं कथितं कथम् आचरणीयं तत्सर्वम् इति मे इदं मतं मत् एतत् कथनं यद् मया कथितं पूर्वं नित्यम् अनुतिष्ठन्ति नित्यं सर्वदा सततं निरंतर रूपेण अनुतिष्ठन्ति अनुपालनां कुर्वन्ति आचरन्ति
एतत् मम अभिप्रायं ये एतस्य मम यथा मया कथितमस्ति पूर्वं किं कथितमस्ति यत्र मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्म चेत्वा इत्यादिकं यत्किमपि अस्ति निराशीर्निर्ममो भूत्वा युध्यस्व विगत्वरा प्रकृते गुणसमूढा इत्यादिकं यत्किमपि उक्तं तत्सर्वम् एतत् मम मतमस्ति। एतत् मतम् एतत् अभिप्रायम् अनुतिष्ठन्ति आचरन्ति अनुसूयन्ता असूयारहितः तत्र गुणेषु गुणानेव पश्यन्ति तत्र दोषदृष्टि नास्ति तेषां तत्र दोषान् न पश्यन्ति असूयन्तः असूयां न कुर्वन्तः श्रद्धावन्तः श्रद्धालवः श्रद्धां कुर्वन्तः ते अपि तादृशा अपि कर्मभिः कर्मबन्धनात् मुच्यन्ते मुक्ता भवन्ति ते कर्मबन्धने बद्धाः कर्मबन्धने न पतन्ति अर्थात ये मानवाः मदाभिप्रायानुगुणं यथा अहं कथयामि तथा वर्तन्ते मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः कथितमस्ति। अतः मया यत् किमपि उक्तमस्ति तत्सर्वं लोकहिताय कथयन्नस्मि। अतः तत्सर्वमपि मया कथितं यस्य तस्य यदि अनुपालनं कुर्वन्ति मदानुप्राय और अभिप्रायानुगुणं विना असूयां श्रद्धया च व्यवहरन् असूयां विना तत्र गुणेषु दोषान् न पश्यन्ति दोषदृष्टि नास्ति पुनः श्रद्धया च सर्वत्र आचरन्ति स्वस्य कर्तव्यस्य पालनं कुर्वन्ति श्रद्धया व्यवहरन्ति तादृशा मानवाः तादृशा पुरुषाः तादृशा सज्जनाः तादृशा तत्त्ववेत्तारः स्वकर्मभिः मुक्ताः भवन्ति स्वकर्मभिः स्वकर्तव्ये पालनेन सर्वदा मुक्ता एव भवन्ति इति अभिप्रायः अस्ति जी। एवं ऐसे श्लोकस्य इस प्रकार से भगवान कृष्ण कहते हैं कि ये मानवाः जो मनुष्य दोष दृष्टि से रहित होकर के असूयन्तः दोष दृष्टि रहिता भवन्ति श्रद्धा पूर्वकम मे मतम मे इदम मतम मैंने ये जो पहले जो मत प्रकट किए हैं इन मतों का पालन करते हुए नित्यम सर्वदा अनुतिष्ठन्ति नित्यानुसरण करते रहते हैं अनुपालनम कुर्वन्ति ते अपि कदापि वो कभी कर्मों के बंधन से वे सदा वे सभी कर्म बंधन कर्म भी मुच्यन्ते सो अपने कर्मों के बंधन से मुक्त हो जाते हैं वो कर्म बंधन में नहीं पड़ते हैं। स्पष्टम जी हरिओम जी स्पष्टम ये त्वेदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञान विमूढास्तान् विद्धि नष्टान् चेतसः ये त्वेतदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञान विमूढास्तान् विद्धि नष्टान् चेतसः। ये तु एतत् अत्र तु अत्र उकारस्य वकार यण संधि अस्ति एतत् अभ्यासूयन्तः ये तु एतत् अभ्यासूयन्तः न अनुतिष्ठन्ति न अत्र दीर्घ संधि अस्ति मे मतम् सर्वज्ञान विमूढान् तान् विद्धि नष्टान् अचेतसः। एवं पदच्छेदास्ति ये तु एतत् अभ्यासूयन्तः न अनुतिष्ठन्ति दीर्घ संधि अस्ति अत्र मे मतम् सर्वज्ञान विमूढान् तान् विद्धि नष्टान् अचेतसः। एवं अत्र पदच्छेदास्ति संधि विच्छेद दृष्ट्या मया पूर्वं सूचितं तथापि पुनः पुनरावृत्ति कुर्वन् अस्मि। तु एतत् अभ्यसूयन्तः तु एतत् अत्र यण संधि अस्ति एतत् अभ्यसूयन्तः अत्र जसत्व तकारस्य दकारः अस्ति अभ्यसूयन्तो न अत्र विसर्गस्य रेफा उकार गुणः अस्ति नानुतिष्ठन्ति अत्र दीर्घ संधि अस्ति सर्वज्ञान विमूढान् तान् अत्र ऋत्व अस्ति विसर्गस्य अनुस्वारः अपि अस्ति अत्र अनुस्वारागमः अस्ति एवं समस्त पद दृष्ट्या अस्ति अत्र सर्वज्ञान विमूढान् सर्वाणि ज्ञानानि सर्वज्ञानानि सर्वाणि ज्ञानानि ज्ञानं ज्ञाने ज्ञानानि अत्र कर्मधारय समासः अस्ति सर्वज्ञानेषु विमूढाः
सर्वज्ञानेषु अत्र सप्तमी व्यक्ति अस्ति, अतः सप्तमी विमूढ़ः तान् सर्वज्ञान विमूढ़ान् द्वितीय व्यक्ति अस्ति, अतः सर्वज्ञानेषु विमूढ़ः तान् अत्र सप्तमी तत्पुरुषमासः अस्ति। अचेतसः नास्ति चेतः येषां ते, अचेतसः नास्ति चेतः येषां ते, अचेतः अचेतसौ अचेतसः नय बहुव्रीहि समासः अस्ति अत्र। अभ्यसूयन्तः एवमेव अत्र कृदन्त रूपम् अस्ति, अभिउपसर्ग असु धातु अत्र क्षत्रि प्रत्यय, असूयन् असूयन् असूयन्तौ असूयन्ता। नष्टान् अत्र नश धातुक्त प्रत्यय अस्ति, नष्ट तेन भवति नष्टा नष्टौ नष्टा नष्टं नष्टौ नष्टान् द्वितीय व्यक्ति बहुवचनस्य रूपम्। एवं व्याकरणं च अस्ति अत्र। इदानीम् अन्वयः ये तु अभ्यसूयन्तः मे एतत् मतं नानुतिष्ठन्ति सर्वज्ञान विमूढ़ान् अचेतसः तान् नष्टान् विद्धि। अन्वयं पुनः एकवारम् अवधानं कुर्वन्तु। अन्वये ये तु अभ्यसूयन्तः मे एतत् मतं नानुतिष्ठन्ति सर्वज्ञान विमूढ़ान् अचेतसः तान् नष्टान् विद्धि। पदार्थं भगवान कृष्ण वदति ये तु ये के ये मनुष्याः ये मानवाः अभ्यसूयन्तः असूयाविष्टाः गुणेषु दोषान् एव पश्यन्ति असूयायुक्ताः सन्ति सर्वदा असूयामेव कुर्वन्ति तादृशाः मे एतत् मतं मम एतत् मतं यत्किमपि मया उपरि पूर्वम् उक्तमस्ति इष्टम् इष्टम् इदम् इष्टं यत् पूर्वं कथितमस्ति मे मतं न मे कथनं नानुतिष्ठन्ति न पालयन्ति पालनं न कुर्वन्ति सर्वज्ञान विमूढ़ान् सकल ज्ञान शून्यान् ते सकल ज्ञान शून्याः सन्ति सकल ज्ञान शून्यान् अचेतसः अविवेकिनः पुनः ते तु अविवेकिनः सन्ति तान् तादृशाः ये सन्ति ते अविवेकिनः तान् किं नष्टान् विद्धि ते तु नष्टा इति एव अवगच्छ इति एव जानीहि इति एव अर्थात् ये मम मतानुसारं मम कथनानुसारं ये मानवाः असूयाविष्टाः सन्ति सर्वदा गुणेषु दोषान् एव पश्यन्ति गुणेषु दोष दृष्टि एव अस्ति सर्वदा सर्वत्र दोषान् एव पश्यन्तः भवन्ति तादृशा मम अभिप्राय तादृशा ये सन्ति मम अभिप्रायानुगुणं यः मार्गः मया सूचितः अस्ति तेन मार्गेण तत्र न गच्छन्ति एव ते तादृशाः ते न मम मया निर्दिष्ट मार्गं न अनुसरन्ति तान् सर्वान् अविवेकिनः ते सर्वे अज्ञानिनः तान् सकलान् अज्ञानी जनान् ज्ञानशून्यान् मृतान् एव ते तु मृतप्रायाः इति एव जानीहि इति एव अवगच्छ इति अभिप्रायः। एवं तत्र भाषायां किमस्ति भगवान कृष्ण वदति यत् ये मनुष्य जो मनुष्य मेरे उक्त मत को मैंने जो मत बताए हैं उन मतों में दोष दृष्टि रखते हैं असूया करते हैं गुणों को भी दोष की दृष्टि से देखते हैं और नानुतिष्ठन्ति मेरे मत का अनुपालना नहीं करते हैं मम मतानुसारम न वर्तन्ते नानुचरन्ति उन संपूर्ण ज्ञान सर्वज्ञान विमूढ़ानु सब संपूर्ण ज्ञानों में मोहित हुए समग्र ज्ञान में मोहित अर्थात एक प्रकार का अज्ञान का पर्दा उनकी बुद्धि के ऊपर पड़ा हुआ है और अचेतस हैं अविवेकी मनुष्य हैं उनको तुम नष्ट हुआ ही जानो उनका जीवन जो है वो किसी प्रकार से भी सार्थक नहीं माना जाएगा क्योंकि वो
पतन मार्ग की ओर चले जा रहे हैं। इसलिए भवता स्वस्य कर्तव्यस्य पालनम करणीयमेव इति मे मतम। स्पष्टं जी? आम स्पष्टं महोदय। इदानीम् स्पष्टं महोदय। अन्तिमः श्लोकः। किम् अन्तिमे श्लोके किमस्ति? सदृशं चेष्टते स्वस्याः प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति। सदृशं चेष्टते स्वस्याः प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति। सदृशं चेष्टते स्वस्याः प्रकृतेः विसर्गस्य रेफास्य उपरि ज्ञानवान् अपि अत्र संयोगः अस्ति। प्रकृतिं मकारस्य अनुस्वारः यान्ति भूतानि निग्रहः किं करिष्यति एषः पदच्छेदपरया स्पष्टः एव अस्ति। व्याकरणदृष्ट्या अत्र संधि प्रकृतेर्ज्ञानवान् इति अत्र विसर्गस्य रेफा अस्ति। एवं ज्ञानवान् अत्र ज्ञान तेन सह मतु प्रत्ययः अस्ति। तेन भवति ज्ञानवत्। पुनः प्रथम व्यक्ति एक वचने तत्र भवति ज्ञानवान् ज्ञानयुक्तः इति अभिप्रायः। अन्वयः ज्ञानवान् अपि प्रकृतेः सदृशं चेष्टते। ज्ञानवान् अपि प्रकृतेः सदृशं चेष्टते भूतानि प्रकृतिं यान्ति निग्रहः किं करिष्यति। ज्ञानवान् अपि प्रकृतेः सदृशं चेष्टते भूतानि प्रकृतिं यान्ति निग्रहः किं करिष्यति इति अन्वयः अस्ति अत्र। इदानीम् अत्र भगवान् कृष्णः एतस्मिन् श्लोके वदति यत् ज्ञानवान् अपि ज्ञानसम्पन्नः अपि प्रकृतेः सदृशं यथा तस्य स्वभावः अस्ति स्वभावस्य सदृशं स्वभावानुगुणमेव चेष्टते चेष्टां कुरुते चेष्टां करोति। तथैव प्राणिनः भूतानि सर्वेपि प्राणिनः प्रकृतिं यान्ति स्वभावम् एव उपगच्छन्ति। यस्य गुण स्वभाव गुण तत्र गुणस्य विषय आगता त्रिगुणमयी प्रकृति एषा। अतः यस्य यादृशी प्रकृति अस्ति यादृशी वृत्ति अस्ति यादृशा गुण अस्ति स तादृशम् एव करोति। अतः भूतानि प्रकृतिं जानति। अतः सर्वे अपि प्राणिनः प्रकृति अनुसारं स्वभावानुसारम् एव वर्तन्ते। अतः निग्रह किं करिष्यति। यदि हठात् बलपूर्वकं तेषां निग्रह अपि क्रियते चेत् तेन किं भविष्यति। यतोहि स्वभावो मूर्धनि वर्तते। यस्य यादृशः स्वभावः अस्ति तेन तादृशं कर्म कर्तव्यम् एव अस्ति। अतः एतस्य अभिप्रायः कः अस्ति ज्ञानवन्तः अपि जन्म जन्मान्तरीय कर्म संस्काराय अस्ति। यतो अस्माकं शरीरमिदं तत्र कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च समप्रतिष्ठा 15 अध्यायः। अतः अस्माकं शरीरम् एतत् कर्मानुबन्धी अस्ति। एतत् शरीरम् अस्माकं कर्मानुबन्धिनी कारणतः जन्म जन्मान्तरीय कर्म संस्कारस्य अनुगुणमेव अस्मिन् जन्मनि प्रवर्तते। अस्माकं पूर्वजन्म कृत कर्म कर्मणः संयोगादेव एतत् शरीरं मानव शरीरं लब्धमस्ति। अत्रापि क्रियमाण कर्म संचित कर्म प्रारब्ध अत्र कीदृशं कस्य अधिक प्रभावः अस्ति तदनुगुणमेव एतस्मिन् जन्मनि प्रवर्तामहे वयम्। अतः अस्मिन् जन्मनि प्रवर्तन्ते। पुनः किं मूर्खाणां विषये किं कथनीयं। तस्मात् सर्वे अपि मन्दाः अथवा ज्ञानिनः चे सर्वेपि स्वभावमेव अनुसरन्ति। अतः न तेषां निग्रहः कथञ्चित् अपि कर्तुं शक्यते। अभिप्रायः अत्र एषः एव अस्ति यस्य यादृशः स्वभावः यस्य यादृशं कर्म यस्य यादृशी प्रवृत्ति स तादृशम् एव करिष्यति। अत्र निग्रहकरणेन कश्चनपि परिणामः समक्षे न आगमिष्यति। अर्थात्
संपूर्ण प्राणिना प्रकृति को ही प्राप्त होते हैं। प्रकृति में जानती ज्ञानवान ज्ञानी मनुष्य भी अपनी प्रकृति के अनुसार ही चेष्टा करते हैं। अतः निग्रह, फिर इसमें किसी का हठ करने से कुछ भी मिलने वाला नहीं है। जतो ही स्वभावो मूर्धनि वर्तते, सत्वरज गुण सत्वरज तम पुनः प्रकृति पुनः स्वभावः एतत् सर्वमपि अस्माकं जन्म जन्मांतर कर्मणां परिणामः एव भवति। तस्मात् अत्र किमपि केनापि कर्तुं शक्यं नास्ति एव। एवं उक्त्वा अद्य 33 श्लोकपर्यन्तं व्याख्या एषा समाप्ता। इदानीं कस्यापि कुत्रापि किमपि प्रष्टव्यं चेत् संक्षेपेण पृष्ट्वा अद्य कक्षायाः समाप्ति। इदानीं 33तम श्लोके स्वस्याः इति पदम् अन्वये कुत्र आगच्छति? अस्तु 33तमे एकनिमेष तिष्ठतु। 33तम श्लोकः ज्ञानवान् स्वस्याः प्रकृते सदृशं, स्वस्याः अत्र आगमिष्यति। ज्ञानवान् अपि स्वस्याः प्रकृते सदृशं चेष्टते। सम्यक जी? हरिओम जी। हरिओम। हरिओम। हाँ जी स्पष्टम जी। हरिओम विद्यालक्ष्मी भगिनी, स्पष्टं वा? स्पष्टं। विद्यालक्ष्मी जी स्पष्टं? स्पष्टं। मम ध्वनि न श्रूयते वा? हाँ श्रूयते श्रूयते। अस्तु जी तर्हि महोदय, हाँ वदतु। सबसे पहले गुरुजनों के चरणों में नमन। अस्तु जय हो। प्रकृति ही शब्दस्य कः अर्थः महोदय अत्र 33 श्लोके? 33 श्लोके प्रकृति शब्दस्य अर्थः स्वभावः। स्वभावः। स्वभावस्य प्रकृते अत्र षष्ठी व्यक्ति प्रयोगः अस्ति। प्रकृते स्वभावस्य सदृशम् अनुरूपम्। आमाम। तो महोदय स्वभाव तो सभी का अलग अलग होता है संसार में। हाँ सत्यम सत्यम। भिन्न भिन्न तस्य यस्य यादृशः गुणः अस्ति तत्र सत्त्वगुण रजोगुण तमोगुण गुणत्रयम् अस्ति किल। आमाम। तत्र यस्य एवं गुण एता बहु तत्र किम् एतस्य बहु गहना अर्थः अस्ति। अस्माकं प्रवृत्ति कीदृशी तत्र स्वभावः अस्माकं सत्त्वगुण प्रभावादिका यदि तदा सत्त्वगुण प्रवृत्ति भवति। यदि सत्त्व रजोगुण प्रभावादिका यः गुणः अधिक प्रभावी भवति तदनुगुणमेव अस्माकं प्रकृति भवति। अस्माकं स्वभावः तदनुगुणः भवति। कोई इंसान इसको कंट्रोल में कर सकता है? हाँ अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते। पर निग्रह किम करिष्यति इस श्लोक में तो ये कहा गया। हाँ परंतु अत्र कर्म तत्र तो अस्ति एव, परंतु अपि चेत् सुदुराचारो भजते माम् अनन्य भाक् साधुरेव स मन्तव्यः सम्यक् व्यवसितो हि सः। भगवता एतदपि उक्तमस्ति। परंतु निग्रह करणेन निग्रह सर्वत्र संभवः न भवति यदि स्वभावः एव तादृशः अस्ति। आमाम। सर्वत्र निग्रहः यदि स्वभावः तत्र इदानीं कश्चन उग्रवादी अस्ति तस्य प्रवृत्ति तथा अस्ति, सः तस्य स्वभावः अस्ति, सः निग्रहं कर्तुं शक्नोति वा? न शक्नोति सः। आमाम। जैसे दुर्योधन का स्वभाव है, क्रूर स्वभाव है। सत्यम स तो धर्म जानामि धर्मम न च मैं निवृत्ति जानामि अधर्मम न च। जैसे वहां भी निग्रह कुछ नहीं करेगा। अगर दुर्योधन चाहे कंट्रोल करना तो उसमें हो सकता है मतलब उसमें परिवर्तन हो सकता है अगर दुर्योधन जैसी किसी की स्थिति हो तो। न तथा न यतो हि तस्य तत्र ज्ञात्वा करोति। यदि ज्ञात्वा न करोति
स ज्ञात्वा करोति, दुर्योधन ज्ञात्वा करोति, यदि ज्ञात्वा करोति तदा तत्र कश्चन मार्गः नास्ति मित्र। आम् महोदय, हा। धन्यवादः। अस्तु अस्तु, भवता जिज्ञासा सम्यक् अस्ति, परन्तु अहं तथा विधा ज्ञानी तु नास्मि, परन्तु तथापि प्रयत्नं करोमि मित्र। अस्तु जी, रविदत्त जी। महोदय, अद्य भवतां चित्रं न दृश्यते स्म। एवं वा? ओ, कथं भवति इति कदाचित् वीडियो इति चिह्नं भवेत्। माइक यत्र अस्ति तदनन्तरं द्वितीयं चिह्नं यदस्ति इदानीं दृश्यते। पुनः तत्र नोदनीयं, स्टार्ट् माई वीडियो इति पुनः नोदनीयम् एकवारम्। अस्तु, आम्। इदानीं तु न दृश्यते महोदय। इदानीं क्षमन्तां, न दृश्यते। इदानीं दृष्टम्। इदानीं दृश्यते। अहं न जानामि स्म एतस्मिन् विषये, भवता न सूचितम् एव पूर्वं। तत्र चाट् बाक्स् मध्ये तु लिखितम् आसीत्, तर्हि अहं चिन्तितवान् मध्ये एवम् अवरोधः भवति, यदि एवं वदामः। भवतु, भवता कथनीयमासीत्, भवतु, चिन्ता नास्ति। इदानीम् अहं न जी। जानामि स्म वस्तुतः एतस्मिन् विषये। अस्तु जी, इदानीम् अस्माकं कक्षा अद्य समाप्ता। समयः किञ्चित् 15 निमेषाः अग्रे जातः। भवतु नाम व्याख्याकरणे तु किञ्चित् समयः अधिकः लगति एव। श्वः अस्माकं श्लोकानाम् उच्चारणाभ्यासः भविष्यति। पार्श्वविरामः एव, श्वः यथा समयम् आगच्छामः। सर्वेषां पुनः धन्यवादः, अभिनन्दनम्। इदानीं समापयामः कक्षाम्। कः वदति कल्याणमन्त्रम्? कृष्णकुमार जी वदति। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम सर्वेभ्यो नमो नमः। शांति शांति। अस्तु जी, अद्य तत्र अस्माकं महोदय। अस्तु जी, नमो नमः। नमो नमः। नमो नमः महोदय। अस्तु मित्र, कृष्णकुमार जी ह्यः न आसीत् भवान्? महोदय, कल पता ही नहीं चला, नेट खोल के देखा कक्षा पहले ही शुरू हो चुकी थी, मुझे लगा 5:30 बजे शुरू होगी। अस्तु अस्तु, तत्र अन्य कार्यक्रमः, तस्मात् वयं 6:00 तु अन्यत्र प्रविष्टाः। भवतु, मध्ये मध्ये एवं भवति एव। अस्तु, नमस्ते सर्वेभ्यः, पुनः मिलामः। अस्तु जी, रविदत्त जी, त्यजामः इदानीं? जी महोदय, ओम समापयामः। ओम।